आपून इन्द्र क्षुमन्तं यनिद्राङ्गाहन्तृहाया मा हस्ते दक्षिणेना विमारित्वा रवि गोर्मेन्दुवि मात्रमभोभिः न हि ीवं नगां वारयन्ते एतोरविन्द्रं तवा प्रस्तो पद्मस्वरं न राधसामर्भिनन्दः प्रदोषदुपगाति शत्रवत्तमगीयमानम् अभिराधसा दुगुरत् आनो भरदक्षिणेनाभिद्मह्येन प्रमृश इन्द्रमानो वसोर्निर्भात् उपक्रमस्वभरदृशत धृष्णो जना अदा अशोष्टरस्य इन्द्रय उनुते अस्मि वादो विप्रे भरि त्वः अस्माभिश्चे तस्यो दुवस्ते वादा अस्मभ्यं विश्वः वसै ईशमक्षोदरन्ते निषुति गणपते गणेश त्वामा